ओंकारबिंदुसंयुक्तं नित्यं ध्यायन्ति योगिनां कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुधरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगिनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपतिः परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् ऋषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराण चतुर्थस्कन्ध अष्टादशोऽध्यायः। पृथिवी दोहन। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पङ्गुं लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमकल्पतरोर्गलितं फलं सुखमुखादमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। मैत्रेय उवाच इत्थं पृथुमभिस्तूय रुषा प्रस्फुरिताधरं पुनराहावनिर्भीता संस्तभ्यात्मानमात्मना। सन्नियच्छाभिभो मन्यं निबोध श्रीश्रावितं च मे सर्वतः सारमादत्ते यथा मधुकरो बुध। अस्मिन् लोके अथवा मुस्मिन् मुनिभिस्तत्त्वदर्शिभिः दृष्ट्वा योगः प्रयुक्ताश्च पुंसां श्रेयः प्रसिद्धये। तानातिष्ठति यः सम्यक् गोपायान् पूर्वदर्शितान् अवरः श्रद्धयोपेत उपयान् विन्दतेञ्जसा। तान् अनादृत्य जो विद्वान् अर्थानारभते स्वयं तस्य विभिचरन्त्यार्था आरब्धाश्च पुनः पुनः। पुरा सृष्टा योषधयो ब्रह्मणा जाविसम्पते भुज्यमाना मया दृष्टा असद्भिरधृतव्रतैः। अपालिता नादृता च भवद्भिर्लोकपालकैः चोरीभूतेऽथ लोकेऽहं यज्ञार्थेऽग्रसमोऽसधि। नूनं ता विरुधः किर्ण मयि कालेन भूयसा तत्र तत्र योगेन दृष्टेन भावाना दातुमर्हति। वत्सं कल्पय मे वीर येनाहं वत्सला तव ध्योक्ष्ये क्षीरमयान् कामान् अनुरूपं च दोहनं। दोग्धारं च महाबाहो भूतानां भूतभावन अन्नं ईप्सितमूर्जस्वत् भगवान् वाञ्छते यदि।
समां च कुरु मां राजन् देवभृष्टं यथापय अपर्तावपि भद्रं ते उपावर्तेत मे विभो इति प्रियं हितं वाक्यं भुव आदाय भूपति वत्सं कृत्वा मनुं पाशा वधूहत् सकलौषधिः तथा परे च सर्वत्र सारमाददते बुधा ततोऽन्ये च यथा कामं दुदुः पृथुभाविताम् ऋषयो दुदुर्देवीम् इन्द्रिये स्वधसत्तम वत्सं बृहस्पतिं कृत्वा पयश्चन्दोमयं शुचि कृत्वा वत्सं सुरगणा इन्द्रं सोमं मधुदुहन् हिरण्मयेन पात्रेण वीर्यमोजबलं पय दैतेया दानवा वत्सं प्रह्लादमसुरसभं विधायात् दुहुदहन् क्षीरम् अयः पात्रे सुरासवम् गन्धर्वाप्सरसोऽधुक्यन् पात्रे पद्ममये पय वत्सं विश्वावसं कृत्वा गान्धर्वं मधुसौभगम् वत्सेन पितरोर्यम्ना कव्यं क्षीरं मधोक्षुत आमपात्रे महाभागा श्रद्धया श्राद्धदेवतः प्रकल्प्य वत्सं कपिलं सिद्धा संकल्पनामयं सिद्धिं नभसि विद्यां च ये च विद्याधरादय अन्ये च मायिनो मायाम् अन्तर्धाना भूतात्मनां मयं प्रकल्प्य वत्सं ते दुदुर्हु धारणामयम् यक्ष रक्षांसि भूतानि ईशाचः पिशितासन भूतेश वत्सा दुदुः कपाले क्षतजासवम् तथा हयो दन्दशूका सर्पानागाश्च तक्षकं विधाय वत्सं दुहुदुर्बीळपात्रे विसंपयः पशवो जवसं क्षीरं वत्सं कृत्वा च गोवृषम् अरण्यपात्रचाधुक्यं मृगेन्द्रेण च दंष्ट्रिण क्रव्यादाः प्राणिन क्रव्यं दुदुः स्वे कळेवरे सुपर्ण वत्सा विहगा चरं च चरमेव च बटवत्सा वनस्पतयः पृथक् रसमयं पयः गिरयो हिमवद्वत्सा नानाधातून् स्वसानुषुः सर्वे स्वमुख्यवत्सेन स्वे स्वे पात्रे पृथक् पयः सर्वकामदुघां पृथ्वीं दुदुः पृथुभाविताम् एवं कृत्वा दयः पृथ्वीम् अन्नादाः सुन्नवात्मनः दोहवत्सादिभेदेन क्षीरभेदं कुरुद्वः ततो महीपतिः प्रीतः सर्वकामः दुघां पृथुः दुहितृत्वे चकोरे मां प्रेम्णा दुहितृवत्सलः चूर्णयन् स्वजनस्फुट्या गिरिकूटा निराजराट् भूमण्डलम् इदं वन्यः प्रायश्चक्रे समं विभुः अथास्मिन् भगवान् वन्यः प्रजानां वृत्तिदः पिता निवासान् कल्पयन् चक्रे तत्र तत्र यथार्हतः ग्रामान् पुरः पत्तनानि दुर्गाणि विविधानि च घोषान् व्रजान् शशिबिरान् नकरान् खेटखर्बटान् प्राक्पृथरीह नैवेशा पुरग्रामादिकल्पना यथा सुखं वसन्ति स्म तत्र तत्र कुतो भया इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पृथुविजये अष्टादशोऽध्यायः। भीमस्यापि रणे भङ्गो मुनेऽपि मतिभ्रमं यदि शुद्धम् अशुद्धं वा मम दोषः न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।